ॐ वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसीतिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे यजे न कल्पन्ताम् प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चितं च म आधीतं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे यजेन कल्पन्ताम् ओजश्च मे सहश्च म आत्मा च मे धनुश्च मे शर्मश्च मे वर्मश्च मे गानिश्च मे स्त्रीनिश्च मे पर्वंश्च मे शरीराणि च म आयुश्च मे जरा च मे यजेन कल्पन्ताम् ज्येष्ठं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे भस्स मे भस्स मे जेमा च मे महिमा च मे वरिमा च मे प्रथिमा च मे भर्सिमा च मे द्राधिमा च मे यजेन कल्पन्ताम् हरिः ॐ सत्यं च मे श्रद्धा च मे जगत् च मे धनं च मे विश्वं च मे महश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सुकृतं च मे सुकृतं च मे यजेन कल्पन्ताम् मृतं च मे यक्ष्मं च मे नामय च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुशाश्च मे सुदीनं च मे यजेन कल्पन्ताम् यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविद्य मे जात्रं च मे सुश्च मे रसोश्च मे क्षीरं च मे लयश्च मे यजेन कल्पन्ताम् सं च मे प्रियं च मे नुकामश्च मे कामश्च मे सोमनसश्च मे भगश्च मे द्रविणं च मे भद्रं च मे श्रेयश्च मे वसीयश्च मे यशश्च मे यजेन कल्पन्ताम्